शत्रु का स्वप्न अधूरा रह जाएगा। यानी जो शत्रु आपको बर्बाद करने का स्वप्न देख रहा है, उसका सपना कभी पूरा नहीं होगा भक्तों, क्योंकि भगवान गणेश जी के इस मंत्र की साधना करने वाले भक्तों की रक्षा खुद भगवान गणेश करते हैं। सनातन धर्म शास्त्रों के अनुसार सभी ग्रहों के कुप्रभावों को ठीक करने के साथ साथ भूत पिशाच और मानव रूपी शत्रुओं से मुक्ति पाने के लिए भगवान गणेश जी के इस मंत्र का जाप करना या उच्चारण पाठ को श्रवण करना बहुत ही लाभकारी साबित होता है भक्तों। धन ऐश्वर्य मान सम्मान में वृद्धि पाने के साथ साथ सभी बाधाओं से मुक्त रहने के लिए अगर आप भी इस मंत्र उच्चारण पाठ में शामिल होना चाहते हैं तो ध्यान पूर्वक इस नियम का पालन करते हुए मंत्र उच्चारण पाठ को श्रवण करके देख लें भक्तों। मंत्र खत्म होते ही आपकी मनोकामनाएं पूर्ण होने लगेगी। अपना कर्म सही रखें और जब भी मौका मिले भगवान गणेश जी का ध्यान करते हुए जीवन भर ग्रहों के कुप्रभावों और दुष्ट शत्रुओं से मुक्त रखने के साथ साथ सभी मनोकामनाओं को पूर्ण करने की विनती। गणेश जी से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। गणेश जी आपके सभी शत्रुओं को आपसे दूर करके आपका जीवन खुशहाल बनाना प्रारंभ कर देंगे भक्तों। सच्ची श्रद्धा भाव से पूरा श्रवण करें। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाच तह पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। राक्षसासुर वेताल ग्रह भूत पिशाचतः पासाम कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः।
राक्षसासुर वेताल ग्रह भूत पिशाचतः पासां कुशधरः पातु रजः सत्व तमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रह दारान् सुतान् सखिन् ॐ गणपतये शत्रुहन्ताय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान गणेश पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुने।